अथ श्री कात्यायनी स्तुति। श्रीराम उवाच। नमस्ते त्रिजगन्वन्द्ये संग्रामे जयदायिनि प्रसीद विजयं देहि कात्यायनि नमोऽस्तुते सर्वशक्तिमये दुष्टरिपुनिग्रहकारिणि दुष्टजृम्भिणि संग्रामे जयं देहि नमोऽस्तुते त्वमेका परमा शक्ति सर्वभूतेष्वस्थिता दुष्टान् संहर संग्रामे जयं देहि नमोऽस्तुते रणप्रिये रक्तभक्षे मांसभक्षणकारिणि प्रपन्नार्ति हरे युद्धे जयं देहि नमोऽस्तुते खट्वांगासि करे मुण्ड मालाद्योतितविग्रहे ये त्वां स्मरन्ति दुर्गेषु तेषां दुःखहरा भवा त्वत्पादपङ्कजाद्दैन्यं नमस्ते शरणप्रिये विनाशाय रणे शत्रुं जयं देहि नमोऽस्तुते अचिन्त्य विक्रमे चिन्त्य रूपसौन्दर्यशालिनी अचिन्त्य चरिते चिन्त्ये जयं देहि नमोऽस्तुते ये त्वां स्मरन्ति दुर्गेषु देवीं दुर्गविनाशिनीं नावसीदन्ति दुर्गेषु जयं देहि नमोऽस्तुते महिषासुरप्रिये संख्ये महिषासुरमर्दिनी शरण्ये गिरिकन्ये मे जयं देहि नमोऽस्तुते प्रसन्नवदने चण्डी चण्डासुरविमर्दिनी संग्रामे विजयं देहि शत्रुञ्जहि नमोऽस्तुते रक्ताक्षि रक्तदशने रक्तचर्चितगात्रके रक्तबीजन्निहन्त्रि त्वयि जयं देहि नमोऽस्तुते निशुम्भ संहन्त्री विश्वकर्त्री सुरेश्वरी जहि शत्रुं रणे नित्यै जयं देहि नमोऽस्तुते भवान्येतत्सर्वमेव त्वं पालयसि सर्वदा रक्ष विश्वम् इदं मातः हत्वैतान् दुष्टराक्षसान् त्वं हि सर्वगता शक्तिः दुष्टमर्दनकारिणी प्रसीद जगतां मातः जयं देहि नमोऽस्तुते दुर्वृत्तवृन्ददमिनी सद्वृत्तपरिपालिनी निपातय रणे शत्रुं जयं देहि नमोऽस्तुते कात्यायनी जगन्मातः प्रपन्नार्ति हरे शिवे संग्रामे विजयं देहि
भयेभ्यः पाहि सर्वदा भयेभ्यः पाहि सर्वदा भयेभ्यः पाहि सर्वदा। इति श्रीमहाभागवते महापुराणे श्रीरामकृत कात्यायनी स्तुतिः समाप्ता।